श्री सूर्यमंडलस्तोत्र। नमः सवित्रे जगदेकचक्षुषे जगत प्रसूति स्थितिनाशहेतवे त्रयीमयाय त्रिगुणात्मधारिणे विरंचि नारायण शंकरात्मने। नमोस्तु सूर्याय सहस्ररश्मये सहस्रशाखान्वितसंभवात्मने। सहस्रयोगोद्भवभावभागिने सहस्रसंख्या युगधारिणे नमः। यनमण्डलं दीप्तिकरं विशालं रत्नप्रभं तीव्रमनादिरूपं दारिद्र्यदुःखक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं देवगणैः सुपूजितं विप्रैः स्तुतं पावनमुक्तिकोविदं तं देवदेवं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं ज्ञानघनं त्वगम्यं त्रैलोक्यपूज्यं त्रिगुणात्मरूपं समस्ततेजोमय दिव्यरूपं पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं गूढमतिप्रबोधं धर्मस्य वृद्धिं कुरुते जनानां यत् सर्वपापक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं व्याधिविनाशदक्षं यद्रज्ञजुहुषामसु सम्प्रगीतं प्रकाशितं ये न च भूर्भुवः स्वः पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घः यद्योगिनो योगजुषां च सङ्घः पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं सर्वजनैश्च पूजितं ज्योतिश्च कुर्यादिहमर्त्यलोके यत् कालकालाद्यमनादिरूपं पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं विष्णुचातुर्मुखाख्यं यदक्षरं पापहरं जनानां यत् कालकल्पाक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं विश्वसृजं प्रसिद्ध मुत्पत्तिरक्षा प्रलय प्रगल्भं यस्मिन् जगत् संहरतेऽखिलं च पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं सर्वगतस्य विष्णो प्रात्मा परं धाम विशुद्धतत्त्वं सूक्ष्मान्तरैर्योगपथानुगम्यं पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घः यनमण्डलं वेदविदः स्मरन्ति पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं वेदविदोपगीतं यद्योगिनां योगपथानुगम्यं तत्सर्ववेद्यं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं। सूर्यमण्डलस्तोत्रं यः पठेत् सततं नरः सर्वपापविशुद्धात्मा सूर्यलोके महीयते। श्रीसूर्याष्टकं जगन्नाथमेकं जगत्प्राणरूपं जगत्कारणं सर्वदारक्षकं च जगत्स्वामिनं व्यापकं ह्येकमात्रं स्वयं ज्योतिरूपं च सूर्यं नमामि
जगन्नायकं विश्ववन्द्यं वरेण्यं जगत्स्वामिनं सूर्यमूर्तिं सुपूज्यं जगच्चक्षुरूपं प्रकाशं ह्यनन्तं स्वयं ज्योतिरूपं च सूर्यं नमामि सदा एकचक्रं प्रभं देवदेवं प्रदीपं महातेजरूपं च शुभ्रं सदैवं प्रभुं वेदवेदान्तवेद्यं स्वयं ज्योतिरूपं च सूर्यं नमामि सदा सच्चिदानन्दमेकं परेशं सदा नेत्रयोः विद्यमानस्वरूपं सदा मण्डले ब्रह्मरूपं वरेण्यं स्वयं ज्योतिरूपं च सूर्यं नमामि निजं निर्गुणं तत्त्वमस्यादिलक्ष्यं सदा निर्मलं सत्यमानन्दमेकं सदाद्यन्तशून्यं च तेजो ह्यखण्डं स्वयं ज्योतिरूपं च सूर्यं नमामि यमरूपकं वेदविदो स्मरन्ति गच्छन्ति यन्मण्डलं तत्त्ववन्तः गायन्ति यमरूपकं सामवेदाः स्वयं ज्योतिरूपं च सूर्यं नमामि चतुर्बाहुकं कुण्डलं रत्नयुक्तं किरीटं तथा रक्तवस्त्रं च सौम्यं सदा वालखिल्यादिभिः स्तुत्यरूपं स्वयं ज्योतिरूपं च सूर्यं नमामि जगत्सर्जको ब्रह्मरूपस्त्वमेव जगत्पालको विष्णुरूपस्त्वमेव जगन्नाशको रुद्ररूपस्त्वमेव स्वयं ज्योतिरूपं च सूर्यं नमामि समर्पयामि सूर्याय सूर्याष्टकमिदं स्तवं तव दर्शनमिच्छामि प्रसन्नो भव सर्वदा नमः सवित्रे जगदेकचक्षुषे जगत प्रसूति स्थितिनाशहेतवे त्रयीमयाय त्रिगुणात्मधारिणे विरञ्चि नारायण शङ्करात्मने नमोऽस्तु सूर्याय सहस्ररश्मये सहस्रशाखान्वितसम्भवात्मने सहस्रयोगोद्भवभावभागिने सहस्रसङ्ख्या युगधारिणे नमः यन्मण्डलं दीप्तिकरं विशालं रत्नप्रभं तीव्रमनादिरूपं दारिद्र्यदुःखक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं देवगणैः सुपूजितं विप्रैः स्तुतं पावनमुक्तिकोविदं तं देवदेवं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं ज्ञानघनं त्वगम्यं त्रैलोक्यपूज्यं त्रिगुणात्मरूपं समस्ततेजोमय दिव्यरूपं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं गूढमतिप्रबोधं धर्मस्य वृद्धिं कुरुते जनानां यत् सर्वपापक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं व्याधिविनाशदक्षं यद्रज्ञजुहुसामसु सम्प्रगीतं प्रकाशितं ये न च भूर्भुवः स्वः पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घः यद्योगिनो योगजुषां च सङ्घः
पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं सर्वजनैश्च पूजितं ज्योतिश्च कुर्यादिहमर्त्यलोके यत् कालकालाद्यमनादिरूपं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं विष्णुचातुर्मुखाख्यं यदक्षरं पापहरं जनानां यत् कालकल्पाक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं विश्वसृजं प्रसिद्धमुत्पत्तिरक्षा प्रलय प्रगल्भं यस्मिन् जगत् संहरतेऽखिलं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं सर्वगतस्य विष्णो प्रात्मा परं धाम विशुद्धतत्त्वं सूक्ष्मान्तरैर्योगपथानुगम्यं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घः यन्मण्डलं वेदविदः स्मरन्ति पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं वेदविदोपगीतं यद्योगिनां योगपथानुगम्यं तत्सर्ववेद्यं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं सूर्यमण्डलसुस्तोत्रं यः पठेत् सततं नरः सर्वपापविशुद्धात्मा सूर्यलोके महीयते। श्रीसूर्याष्टकम् जगन्नाथमेकं जगत्प्राणरूपं जगत्कारणं सर्वदारक्षकं च जगत्स्वामिनं व्यापकं ह्येकमात्रं स्वयं ज्योतिरूपं च सूर्यं नमामि जगन्नायकं विश्ववन्द्यं वरेण्यं जगत्स्वामिनं सूर्यमूर्तिं सुपूज्यं जगच्चक्षुरूपं प्रकाशं ह्यनन्तं स्वयं ज्योतिरूपं च सूर्यं नमामि सदा एकचक्रं प्रभं देवदेवं प्रदीपं महातेजरूपं च शुभ्रं सदैवं प्रभुं वेदवेदान्तवेद्यं स्वयं ज्योतिरूपं च सूर्यं नमामि सदा सच्चिदानन्दमेकं परेशं सदा नेत्रयोः विद्यमानस्वरूपं सदा मण्डले ब्रह्मरूपं वरेण्यं स्वयं ज्योतिरूपं च सूर्यं नमामि निजं निर्गुणं तत्त्वमस्यादिलक्ष्यं सदा निर्मलं सत्यमानन्दमेकं सदाद्यन्तशून्यं च तेजो ह्यखण्डं स्वयं ज्योतिरूपं च सूर्यं नमामि यमरूपकं वेदविदो स्मरन्ति गच्छन्ति यन्मण्डलं तत्त्ववन्तः गायन्ति यमरूपकं सामवेदाः स्वयं ज्योतिरूपं च सूर्यं नमामि चतुर्बाहुकं कुण्डलं रत्नयुक्तं किरीटं तथा रक्तवस्त्रं च सौम्यं सदा वालखिल्यादिभिः स्तुत्यरूपं स्वयं ज्योतिरूपं च सूर्यं नमामि जगत्सर्जको ब्रह्मरूपस्त्वमेव जगत्पालको विष्णुरूपस्त्वमेव जगन्नाशको रुद्ररूपस्त्वमेव स्वयं ज्योतिरूपं च सूर्यं नमामि समर्पयामि सूर्याय सूर्याष्टकमिदं स्तवं तव दर्शनमिच्छामि प्रसन्नो भव सर्वदा नमः सवित्रे जगदेकचक्षुषे
जगत प्रसूति स्थितिनाश हेतवे त्रयीमयाय त्रिगुणात्मधारिणे विरञ्चि नारायण शङ्करात्मने नमोऽस्तु सूर्याय सहस्ररश्मये सहस्रशाखान्वितसम्भवात्मने सहस्रयोगोद्भवभावभागिने सहस्रसङ्ख्या युगधारिणे नमः यनमण्डलं दीप्तिकरं विशालं रत्नप्रभं तीव्रमनादिरूपं दारिद्र्यदुःखक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं देवगणैः सुपूजितं विप्रैः स्तुतं पावनमुक्तिकोविदं तं देवदेवं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं ज्ञानघनं त्वगम्यं त्रैलोक्यपूज्यं त्रिगुणात्मरूपं समस्ततेजोमय दिव्यरूपं पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं गूढमतिप्रबोधं धर्मस्य वृद्धिं कुरुते जनानां यत् सर्वपापक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं व्याधिविनाशदक्षं यद्रज्ञजुहुषामसु सम्प्रगीतं प्रकाशितं ये न च भूर्भुवः स्वः पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घः यद्योगिनो योगजुषां च सङ्घः पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं सर्वजनैश्च पूजितं ज्योतिश्च कुर्यादिहमर्त्यलोके यत् कालकालाद्यमनादिरूपं पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं विष्णुचातुर्मुखाख्यं यदक्षरं पापहरं जनानां यत् कालकल्पाक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं विश्वसृजं प्रसिद्धमुत्पत्तिरक्षा प्रलय प्रगल्भं यस्मिन् जगत् संहरतेऽखिलं च पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं सर्वगतस्य विष्णो प्रात्मा परं धाम विशुद्धतत्त्वं सूक्ष्मान्तरैर्योगपथानुगम्यं पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घः यनमण्डलं वेदविदः स्मरन्ति पुनातु मां तत्सवितुर्वरेण्यं यनमण्डलं वेदविदोपगीतं यद्योगिनां योगपथानुगम्यं तत्सर्ववेद्यं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं सूर्यमण्डलसुस्तोत्रं यः पठेत् सततं नरः सर्वपापविशुद्धात्मा सूर्यलोके महीयते। श्रीसूर्याष्टकं जगन्नाथमेकं जगत्प्राणरूपं जगत्कारणं सर्वदा रक्षकं च जगत्स्वामिनं व्यापकं ह्येकमात्रं स्वयं ज्योतिरूपं च सूर्यं नमामि। जगन्नायकं विश्ववन्द्यं वरेण्यं जगत्स्वामिनं सूर्यमूर्तिं सुपूज्यं
जगच्चक्षुरूपं प्रकाशं ह्यनन्तं स्वयं ज्योतिरूपं च सूर्यं नमामि। सदा एकचक्रं प्रभं देवदेवं प्रदीपं महातेजरूपं च शुभ्रं सदैवं प्रभुं वेदवेदान्तवेद्यं स्वयं ज्योतिरूपं च सूर्यं नमामि। सदा सच्चिदानन्दमेकं परेशं सदा नेत्रयोः विद्यमानस्वरूपं सदा मण्डले ब्रह्मरूपं वरेण्यं स्वयं ज्योतिरूपं च सूर्यं नमामि। निजं निर्गुणं तत्त्वमस्यादिलक्ष्यं सदा निर्मलं सत्यमानन्दमेकं सदाद्यन्तशून्यं च तेजो ह्यखण्डं स्वयं ज्योतिरूपं च सूर्यं नमामि। यमरूपकं वेदविदो स्मरन्ति गच्छन्ति यन्मण्डलं तत्त्ववन्तः गायन्ति यमरूपकं सामवेदाः स्वयं ज्योतिरूपं च सूर्यं नमामि। चतुर्बाहुकं कुण्डलं रत्नयुक्तं किरीटं तथा रक्तवस्त्रं च सौम्यं सदा वालखिल्यादिभिः स्तुत्यरूपं स्वयं ज्योतिरूपं च सूर्यं नमामि। जगत्सर्जको ब्रह्मरूपस्त्वमेव जगत्पालको विष्णुरूपस्त्वमेव जगन्नाशको रुद्ररूपस्त्वमेव स्वयं ज्योतिरूपं च सूर्यं नमामि। समर्पयामि सूर्याय सूर्याष्टकमिदं स्तवं तव दर्शनमिच्छामि प्रसन्नो भव सर्वदा। नमः सवित्रे जगदेकचक्षुषे जगत प्रसूति स्थितिनाशहेतवे त्रयीमयाय त्रिगुणात्मधारिणे विरञ्चि नारायण शङ्करात्मने। नमोऽस्तु सूर्याय सहस्ररश्मये सहस्रशाखान्वितसम्भवात्मने सहस्रयोगोद्भवभावभागिने सहस्रसङ्ख्या युगधारिणे नमः। यन्मण्डलं दीप्तिकरं विशालं रत्नप्रभं तीव्रमनादिरूपं दारिद्र्यदुःखक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं। यन्मण्डलं देवगणैः सुपूजितं विप्रैः स्तुतं पावनमुक्तिकोविदं तं देवदेवं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं। यन्मण्डलं ज्ञानघनं त्वगम्यं त्रैलोक्यपूज्यं त्रिगुणात्मरूपं समस्ततेजोमय दिव्यरूपं पुनातु मां तत्सवितुर्वरेण्यं। यन्मण्डलं गूढमतिप्रबोधं धर्मस्य वृद्धिं कुरुते जनानां यत् सर्वपापक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं। यन्मण्डलं व्याधिविनाशदक्षं यद्रज्ञजुहुषामसु सम्प्रगीतं प्रकाशितं येन च भूर्भुवः स्वः पुनातु मां तत्सवितुर्वरेण्यं। यन्मण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घः यद्योगिनो योगजुषां च सङ्घः पुनातु मां तत्सवितुर्वरेण्यं। यन्मण्डलं सर्वजनैश्च पूजितं
ज्योतिश्च कुर्यादिहमर्त्यलोके यत्कालकालाद्यमनादिरूपं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं विष्णुचातुर्मुखाख्यं यदक्षरं पापहरं जनानां यत्कालकल्पाक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं विश्वसृजं प्रसिद्धमुत्पत्तिरक्षा प्रलय प्रगल्भं यस्मिन् जगत् संहरतेऽखिलं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं सर्वगतस्य विष्णो प्रात्मा परम धाम विशुद्धतत्त्वं सूक्ष्मान्तरैर्योगपथानुगम्यं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घः यन्मण्डलं वेदविदः स्मरन्ति पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं वेदविदोपगीतं यद्योगिनां योगपथानुगम्यं तत्सर्ववेद्यं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं सूर्यमण्डलसुस्तोत्रं यः पठेत् सततं नरः सर्वपाप विशुद्धात्मा सूर्यलोके महीयते। श्री सूर्याष्टक जगन्नाथमेकं जगत् प्राणरूपं जगत् कारणं सर्वदारक्षकं च जगत् स्वामिनं व्यापकं ह्येकमात्रं स्वयं ज्योतिरूपं च सूर्यं नमामि जगन्नायकं विश्ववन्द्यं वरेण्यं जगत् स्वामिनं सूर्यमूर्तिं सुपूज्यं जगच्चक्षुरूपं प्रकाशं ह्यनन्तं स्वयं ज्योतिरूपं च सूर्यं नमामि सदा एकचक्रं प्रभं देवदेवं प्रदीपं महातेजरूपं च शुभ्रं सदैवं प्रभुं वेदवेदान्तवेद्यं स्वयं ज्योतिरूपं च सूर्यं नमामि सदा सच्चिदानन्दमेकं परेशं सदा नेत्रयोः विद्यमानस्वरूपं सदा मण्डले ब्रह्मरूपं वरेण्यं स्वयं ज्योतिरूपं च सूर्यं नमामि निजं निर्गुणं तत्त्वमस्यादिलक्ष्यं सदा निर्मलं सत्यमानन्दमेकं सदाद्यन्तशून्यं च तेजो ह्यखण्डं स्वयं ज्योतिरूपं च सूर्यं नमामि यमरूपकं वेदविदो स्मरन्ति गच्छन्ति यन्मण्डलं तत्त्ववन्तः गायन्ति यमरूपकं सामवेदाः स्वयं ज्योतिरूपं च सूर्यं नमामि चतुर्बाहुकं कुण्डलं रत्नयुक्तं किरीटं तथा रक्तवस्त्रं च सौम्यं सदा वालखिल्यादिभिः स्तुत्यरूपं स्वयं ज्योतिरूपं च सूर्यं नमामि जगत्सर्जको ब्रह्मरूपस्त्वमेव जगत्पालको विष्णुरूपस्त्वमेव जगन्नाशको रुद्ररूपस्त्वमेव स्वयं ज्योतिरूपं च सूर्यं नमामि समर्पयामि सूर्याय सूर्याष्टकमिदं स्तवं तव दर्शनमिच्छामि प्रसन्नो भव सर्वदा नमः सवित्रे जगदेकचक्षुषे जगत प्रसूति स्थितिनाशहेतवे त्रयीमयाय
त्रिगुणात्मधारिणे विरञ्चि नारायण शङ्करात्मने। नमोऽस्तु सूर्याय सहस्ररश्मये सहस्रशाखान्वितसम्भवात्मने। सहस्रयोगोद्भवभावभागिने सहस्रसङ्ख्या युगधारिणे नमः। यनमण्डलं दीप्तिकरं विशालं रत्नप्रभं तीव्रमनादिरूपं दारिद्र्यदुःखक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं देवगणैः सुपूजितं विप्रैः स्तुतं पावनमुक्तिकोविदं तं देवदेवं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं ज्ञानघनं त्वगम्यं त्रैलोक्यपूज्यं त्रिगुणात्मरूपं समस्ततेजोमयदिव्यरूपं पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं गूढमतिप्रबोधं धर्मस्य वृद्धिं कुरुते जनानां यत् सर्वपापक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं व्याधिविनाशदक्षं यद्रज्ञजुहुषामसु सम्प्रगीतं प्रकाशितं येन च भूर्भुवः स्वः पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घः यद्योगिनो योगजुषां च सङ्घः पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं सर्वजनैश्च पूजितं ज्योतिश्च कुर्यादिहमर्त्यलोके यत् कालकालाद्यमनादिरूपं पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं विष्णुचातुर्मुखाख्यं यदक्षरं पापहरं जनानां यत् कालकल्पाक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं विश्वसृजं प्रसिद्धमुत्पत्तिरक्षा प्रलयप्रगल्भं यस्मिन् जगत् संहरतेऽखिलं च पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं सर्वगतस्य विष्णो रात्मा परं धाम विशुद्धतत्त्वं सूक्ष्मान्तरैर्योगपथानुगम्यं पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घः यनमण्डलं वेदविदः स्मरन्ति पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं वेदविदोपगीतं यद्योगिनां योगपथानुगम्यं तत्सर्ववेद्यं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं। सूर्यमण्डलसुस्तोत्रं यः पठेत् सततं नरः सर्वपापविशुद्धात्मा सूर्यलोके महीयते। श्रीसूर्याष्टकम् जगन्नाथमेकं जगत्प्राणरूपं जगत्कारणं सर्वदारक्षकं च जगत्स्वामिनं व्यापकं ह्येकमात्रं स्वयं ज्योतिरूपं च सूर्यं नमामि। जगन्नायकं विश्ववन्द्यं वरेण्यं जगत्स्वामिनं सूर्यमूर्तिं सुपूज्यं जगच्चक्षुरूपं
प्रकाशं ह्यनन्तं स्वयं ज्योतिरूपं च सूर्यं नमामि सदा एकचक्रं प्रभं देवदेवं प्रदीपं महातेजरूपं च शुभ्रं सदैवं प्रभुं वेदवेदान्तवेद्यं स्वयं ज्योतिरूपं च सूर्यं नमामि सदा सच्चिदानन्दमेकं परेशं सदा नेत्रयोः विद्यमानस्वरूपं सदा मण्डले ब्रह्मरूपं वरेण्यं स्वयं ज्योतिरूपं च सूर्यं नमामि निजं निर्गुणं तत्त्वमस्यादिलक्ष्यं सदा निर्मलं सत्यमानन्दमेकं सदाद्यन्तशून्यं च तेजो ह्यखण्डं स्वयं ज्योतिरूपं च सूर्यं नमामि यमरूपकं वेदविदो स्मरन्ति गच्छन्ति यन्मण्डलं तत्त्ववन्तः गायन्ति यमरूपकं सामवेदाः स्वयं ज्योतिरूपं च सूर्यं नमामि चतुर्बाहुकं कुण्डलं रत्नयुक्तं किरीटं तथा रक्तवस्त्रं च सौम्यं सदा वालखिल्यादिभिः स्तुत्यरूपं स्वयं ज्योतिरूपं च सूर्यं नमामि जगत्सर्जको ब्रह्मरूपस्त्वमेव जगत्पालको विष्णुरूपस्त्वमेव जगन्नाशको रुद्ररूपस्त्वमेव स्वयं ज्योतिरूपं च सूर्यं नमामि समर्पयामि सूर्याय सूर्याष्टकमिदं स्तवं तव दर्शनमिच्छामि प्रसन्नो भव सर्वदा नमः सवित्रे जगदेकचक्षुषे जगत प्रसूति स्थितिनाशहेतवे त्रयीमयाय त्रिगुणात्मधारिणे विरञ्चि नारायण शङ्करात्मने नमोऽस्तु सूर्याय सहस्ररश्मये सहस्रशाखान्वितसम्भवात्मने सहस्रयोगोद्भवभावभागिने सहस्रसङ्ख्या युगधारिणे नमः यन्मण्डलं दीप्तिकरं विशालं रत्नप्रभं तीव्रमनादिरूपं दारिद्र्यदुःखक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं देवगणैः सुपूजितं विप्रैः स्तुतं भावनमुक्तिकोविदं तं देवदेवं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं ज्ञानघनं त्वगम्यं त्रैलोक्यपूज्यं त्रिगुणात्मरूपं समस्ततेजोमय दिव्यरूपं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं गूढमतिप्रबोधं धर्मस्य वृद्धिं कुरुते जनानां यत् सर्वपापक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं व्याधिविनाशदक्षं यद्रज्ञजुहुषामसु सम्प्रगीतं प्रकाशितं ये न च भूर्भुवः स्वः पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घः यद्योगिनो योगजुषां च सङ्घः पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं सर्वजनैश्च पूजितं ज्योतिश्च कुर्यादिह मर्त्यलोके
यत् कालकालाद्यमनादिरूपं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं विष्णुचातुर्मुखाख्यं यदक्षरं पापहरं जनानां यत् कालकल्पाक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं विश्वसृजं प्रसिद्ध मुत्पत्तिरक्षा प्रलय प्रगल्भं यस्मिन् जगत् संहरतेऽखिलं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं सर्वगतस्य विष्णो प्रात्मा परं धाम विशुद्धतत्त्वं सूक्ष्मान्तरैर्योगपथानुगम्यं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घः यन्मण्डलं वेदविदः स्मरन्ति पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं वेदविदोपगीतं यद्योगिनां योगपथानुगम्यं तत्सर्ववेद्यं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं सूर्यमण्डलसुस्तोत्रं यः पठेत् सततं नरः सर्वपापविशुद्धात्मा सूर्यलोके महीयते। श्रीसूर्याष्टकम् जगन्नाथमेकं जगत्प्राणरूपं जगत्कारणं सर्वदारक्षकं च जगत्स्वामिनं व्यापकं ह्येकमात्रं स्वयं ज्योतिरूपं च सूर्यं नमामि जगन्नायकं विश्ववन्द्यं वरेण्यं जगत्स्वामिनं सूर्यमूर्तिं सुपूज्यं जगच्चक्षुरूपं प्रकाशं ह्यनन्तं स्वयं ज्योतिरूपं च सूर्यं नमामि सदा एकचक्रं प्रभं देवदेवं प्रदीपं महातेजरूपं च शुभ्रं सदैवं प्रभुं वेदवेदान्तवेद्यं स्वयं ज्योतिरूपं च सूर्यं नमामि सदा सच्चिदानन्दमेकं परेशं सदा नेत्रयोः विद्यमानस्वरूपं सदा मण्डले ब्रह्मरूपं वरेण्यं स्वयं ज्योतिरूपं च सूर्यं नमामि निजं निर्गुणं तत्त्वमस्यादिलक्ष्यं सदा निर्मलं सत्यमानन्दमेकं सदाद्यन्तशून्यं च तेजो ह्यखण्डं स्वयं ज्योतिरूपं च सूर्यं नमामि यमरूपकं वेदविदो स्मरन्ति गच्छन्ति यन्मण्डलं तत्त्ववन्तः गायन्ति यमरूपकं सामवेदाः स्वयं ज्योतिरूपं च सूर्यं नमामि चतुर्बाहुकं कुण्डलं रत्नयुक्तं किरीटं तथा रक्तवस्त्रं च सौम्यं सदा वालखिल्यादिभिः स्तुत्यरूपं स्वयं ज्योतिरूपं च सूर्यं नमामि जगत्सर्जको ब्रह्मरूपस्त्वमेव जगत्पालको विष्णुरूपस्त्वमेव जगन्नाशको रुद्ररूपस्त्वमेव स्वयं ज्योतिरूपं च सूर्यं नमामि समर्पयामि सूर्याय सूर्याष्टकमिदं स्तवं तव दर्शनमिच्छामि प्रसन्नो भव सर्वदा नमः सवित्रे जगदेकचक्षुषे जगत प्रसूति स्थितिनाशहेतवे त्रयीमयाय त्रिगुणात्मधारिणे
विरञ्चि नारायण शङ्करात्मने। नमोऽस्तु सूर्याय सहस्ररश्मये सहस्रशाखान्वितसम्भवात्मने। सहस्रयोगोद्भवभावभागिने सहस्रसङ्ख्या युगधारिणे नमः। यनमण्डलं दीप्तिकरं विशालं रत्नप्रभं तीव्रमनादिरूपं दारिद्र्यदुःखक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं देवगणैः सुपूजितं विप्रैः स्तुतं पावनमुक्तिकोविदं तं देवदेवं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं ज्ञानघनं त्वगम्यं त्रैलोक्यपूज्यं त्रिगुणात्मरूपं समस्ततेजोमयदिव्यरूपं पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं गूढमतिप्रबोधं धर्मस्य वृद्धिं कुरुते जनानां यत् सर्वपापक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं व्याधिविनाशदक्षं यद्रज्ञजुहुषामसु सम्प्रगीतं प्रकाशितं ये न च भूर्भुवः स्वः पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घः यद्योगिनो योगजुषां च सङ्घः पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं सर्वजनैश्च पूजितं ज्योतिश्च कुर्यादिहमर्त्यलोके यत् कालकालाद्यमनादिरूपं पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं विष्णुचातुर्मुखाख्यं यदक्षरं पापहरं जनानां यत् कालकल्पाक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं विश्वसृजं प्रसिद्धमुत्पत्तिरक्षा प्रलयप्रगल्भं यस्मिन् जगत् संहरतेऽखिलं च पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं सर्वगतस्य विष्णो प्रात्मा परं धाम विशुद्धतत्त्वं सूक्ष्मान्तरैर्योगपथानुगम्यं पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घः यनमण्डलं वेदविदः स्मरन्ति पुनातु मां तत्सवितुर्वरेण्यं। यनमण्डलं वेदविदोपगीतं यद्योगिनां योगपथानुगम्यं तत्सर्ववेद्यं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं। सूर्यमण्डलसुस्तोत्रं यः पठेत् सततं नरः सर्वपापविशुद्धात्मा सूर्यलोके महीयते। श्रीसूर्याष्टकं जगन्नाथमेकं जगत्प्राणरूपं जगत्कारणं सर्वदारक्षकं च जगत्स्वामिनं व्यापकं ह्येकमात्रं स्वयं ज्योतिरूपं च सूर्यं नमामि। जगन्नायकं विश्ववन्द्यं वरेण्यं जगत्स्वामिनं सूर्यमूर्तिं सुपूज्यं जगच्चक्षुरूपं प्रकाशं ह्यनन्तं स्वयं ज्योतिरूपं च सूर्यं नमामि।
सदा एकचक्रं प्रभं देवदेवं प्रदीपं महातेजरूपं च शुभ्रं सदैवं प्रभुं वेदवेदान्तवेद्यं स्वयं ज्योतिरूपं च सूर्यं नमामि सदा सच्चिदानन्दमेकं परेशं सदा नेत्रयोः विद्यमानस्वरूपं सदा मण्डले ब्रह्मरूपं वरेण्यं स्वयं ज्योतिरूपं च सूर्यं नमामि निजं निर्गुणं तत्त्वमस्यादिलक्ष्यं सदा निर्मलं सत्यमानन्दमेकं सदाद्यन्तशून्यं च तेजो ह्यखण्डं स्वयं ज्योतिरूपं च सूर्यं नमामि यमरूपकं वेदविदो स्मरन्ति गच्छन्ति यन्मण्डलं तत्त्ववन्तः गायन्ति यमरूपकं सामवेदाः स्वयं ज्योतिरूपं च सूर्यं नमामि चतुर्बाहुकं कुण्डलं रत्नयुक्तं किरीटं तथा रक्तवस्त्रं च सौम्यं सदा वालखिल्यादिभिः स्तुत्यरूपं स्वयं ज्योतिरूपं च सूर्यं नमामि जगत्सर्जको ब्रह्मरूपस्त्वमेव जगत्पालको विष्णुरूपस्त्वमेव जगन्नाशको रुद्ररूपस्त्वमेव स्वयं ज्योतिरूपं च सूर्यं नमामि समर्पयामि सूर्याय सूर्याष्टकमिदं स्तवं तव दर्शनमिच्छामि प्रसन्नो भव सर्वदा।